ॐ श्रीमात्रे नमः देवी देवमुपागम्य नीलकण्ठं मम प्रियं कृपया पार्वती प्राह शङ्करं करुणाकरं देव्योवाच ब्रूहीवल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रादलनोपाय मञ्जसैवाधनप्रदं शिव उवाच पूजयन् पार्वतीवाक्या निधमाहामहेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतं सानुजं रामम् साञ्जनेयं सहनुगं प्रणम्या परमानन्दं वक्ष्यहं स्तोत्रमुत्तमं दनदं श्रद्धानानं सन्ध्यः सुलभाकारकं योगक्षेमकरं सत्यं सत्यमे मम पटन्तः पाठयन्तोऽपि ब्रह्मणैरास्तिकोत्तमये धनलाभो भवेदाशो नाशमेति दरिद्रता भूभवांश शभवं भूत्यै भक्तिकल्पलतां शुभम् प्रार्थयत्तां यथा कामम् कामदेनोस्वरूपिणी दनदे दनदे देवी दानशीले दयाकरे त्वं प्रसीदा महेशानि यदर्दं प्रार्थयाम्यहं धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनं धामिके देहि यजमानाय सत्वरं रम्ये रुद्रप्रिये रूपे रामरूपे रामरूपेरतिप्रिये शिकीसकमनोमूर्ते प्रसीदा प्रणते मयि आरक्तचरणं भोजे सिद्धिसर्वा दिव्याम् भरदरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलानीरजलोचने चञ्चरीका चमोचारु श्रीहरकुटिलालके मत्ते भगवती मातः कलकण्ठारवामृते हसावलोकनैर्दिव्यैर्भक्ता रूपलावण्यतारुण्य रूपलावण्यतारुण्यकारुण्यगुणभाजने क्वणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकशिते तत्त्वे धर्माधरे दरालये प्रयच्छायजमानाय धनं धर्मे कसाधनं मा तत्स्वं मे विलम्बेन दिशस्वा जगदम्बिके कृपया करुराघाले प्रादितं कुरु मे शुभे वसुधेवसुधारूपे वसुवासवन्दिते धनधेयजमानाय वरधे वरधा भव ब्रह्मण्यैर्ब्रह्मण्यैर्पूज्ये पार्वतीशिवशङ्करे स्तोत्रं दरिद्रताव्याधिशमनं सुधान प्रथमं श्रीकरे शङ्करे श्रीधे प्रसीदा किंकरे किङ्करे पार्वतीशा प्रसादेन सुरेशा किङ्करे ऋतं श्रद्धया पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षम् धनलाभो भवे ध्रुवं धनदाया नमस्तुभ्यं निधिपद्मादिपाय च भवन्तो तत्प्रसादान्मे धनधान्यादिसम्पदः इति श्रीधनलक्ष्मीस्तोत्रं सम्पूर्णम्